श्रुतिस्मृति पुराणानाम् आलयम् करुणालयम् नमामि भगवत्पाद शंकरं लोकशंकरम्। अपार करुणा सिंधुं ज्ञानदं शांत रूपिणं श्रीचंद्रशेखर गुरुं प्रणमामि मुदान्वहम्। श्री गुरुभ्यो नमः। हरिः ओम्। यस्य प्रातः सवने सोमोऽतिरिच्यते माध्यन्दिनकुं सवनं कामयमाणोऽभ्यतिरिच्यते। गौर्धयति मरुतामिति धयद्वतीषु कुर्वन्ति हिनस्ति वै सन्ध्यधीतम् सन्धीव खलु वा एतद् यत्सवनस्यातिरिच्यते यद्धयद्वतीषु कुर्वन्ति सन्धेः शान्त्यै। गायत्रकुं साम भवति पञ्चदश स्तोमः तेनैव प्रातः सवनान्नयन्ति। मरुत्वतीषु कुर्वन्ति तेनैव माध्यन्दिनात्सवनान्नयन्ति। होतुष्टमसमनोन्नयन्ते होतानुशकुंसति मध्यत एव यज्ञकुं समादधाति। यस्य माध्यन्दिने सवने सोमोऽतिरिच्यते आदित्यं तृतीयसवनं कामयमाणोऽभ्यतिरिच्यते। गौरिवीतकुं साम भवति अतिरिक्तं वै गौरिवीतम् अतिरिक्ते यत्सवनस्यातिरिच्यते अतिरिक्तस्य शान्त्यै। वन्महागुम् असि सूर्येति कुर्वन्ति यस्यैवादित्यस्य सवनस्य कामेनातिरिच्यते तेनैवैनं कामेन समर्थयन्ति। गौरिवीतकुं साम भवति तेनैव माध्यन्दिनात्सवनान्नयन्ति। पञ्चदश स्तोमः तेनैव तृतीयसवनान्नयन्ति। होतुष्टमसमनोन्नयन्ते होतानुशकुंसति मध्यत एव यज्ञकुं समादधाति। यस्य तृतीयसवने सोमोऽतिरिच्येत मुख्यं कुर्वीत यस्योक्थ्येतिरिच्येत अधिरात्रं कुर्वीत यस्याधिरात्रेतिरिच्यते तद्वै दुष्प्रज्ञानम् यजमानं वा एतत्पशव आसाह्ययन्ति। बृहत्साम भवति बृहद्वा इमान् लोकान् दाधार बार्हताः पशवः बृहदैवास्मि पशून् दाधार। शिबिविष्टपतीषु कुर्वन्ति शिबिविष्टो वै देवानां पुष्टम् पुष्टिवैनकुं समर्थयन्ति। होतुष्टमसमनोन्नयन्ते होतानुशकुंसति मध्यत एव यज्ञकुं समादधाति। ॐ